श्रीदत्तमालामन्त्रम् अस्य श्रीदत्तात्रेयमालामहामन्त्रस्य सदाशिव ऋषिः श्री, दत्त श्री दत्तात्रेयो दत्त देवता ओमिति बीजम् स्वाहेति शक्तिः द्रामिति कीलकं श्रीदत्तात्रेयप्रसादसिद्ध्यर्थे जपे विनियोगः ध्यानम् काशीकोल्हामाहुरीसह्यकेषु स्नात्वा जप्त्वा प्राश्यते चान्वहं यः त्यागी भोगी दिव्ययोगी दयालुः अथ मन्त्रः ॐ आं ह्रीं क्रों ऐं क्लीं सौः श्रीं ग्लौं द्रां ॐ नमो भगवते दत्तात्रेयाय स्मरणमात्रसन्तुष्टाय महाभयनिवारणाय महाज्ञानप्रदाय सचिदानन्दात्मने महायोगिने वधूताय अनसूयानन्दवर्धनाय अत्रिपुत्राय सर्वकामफलप्रदाय ॐ भवबन्धविमोचनाय आं साध्यबन्धनाय ह्रीं सर्वविभूतिदाय क्रों साध्याकर्षणाय ऐं वाक्प्रदाय क्लीं जगत्रयवशीकरणाय सौ सर्वमनःक्षोभनाय श्रीं महासम्पत्प्रदाया ग्लौं भूमण्डलाधिपत्यप्रदाय द्रां चिरञ्जीविने वौष वशीकुरु वशीकुरु वौष आकर्षय आकर्षय हों विद्वेषय विद्वेशया, विद्वेशया। फट् उच्छाटय उच्छाटय ठ ठ स्तम्भय स्तम्भया खे खे मारय मारय नमः सम्पन्नाय सम्पन्नाय स्वाहा पोषय पोषय परमन्त्रपरयन्त्रपरतन्त्राणि छिन्दि छिन्दि ग्रहान् निवारय निवारय व्याधिन् विनाशय विनाशय दुःखं हरय हरय दारिद्र्यं विद्रावय विद्रावय मम चित्तं सन्तोषय सन्तोषय सर्वमन्त्रस्वरूपाय सर्वयन्त्रस्वरूपिणे सर्वतन्त्रस्वरूपाय सर्वपल्लवरूपिणी ॐ नमो महासिद्धाय स्वाहा इति श्रीदत्तात्रेयमालामन्त्रः